ओम श्री गुरुभ्यो नमः। यजुर्वेद ஆவணியாவட்டம் மகாசங்கல்பம். எல்லாரும் ஆஜமனியம் பண்ணணும். அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ. இந்த வாத்தியார் கொடுத்த பவித்திரத்தை கையில் போட்டுண்டு 2 பில்லு காலு கீழே போட்டுண்டு கையை அலம்பிக்கணும். ஒரு 3 பில்லுக்கு மேலே கையில் இந்த ஃபிங்கர்ஸில் இடுக்கிக்கணும். எல்லோரும் நிறுத்தி சொல்லுங்கோ. சுக்லாம்பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வவிக்ன உபசாந்தயே. ஓம் பூஹ ஓம் புவஹ ஓம் சுவஹ ஓம் மஹ ஓம் ஜனஹ ஓம் தபஹ ஓகும் சத்யம் ஓம் தத்சவிதுர்வரேண்யம் भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम आपः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्सुवरो ममोपात्त समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्य अभ्यन्तरः शुचिः मानसं वाचिकं पापं कर्मणा समुपार्जितं श्रीराम स्मरणेनैव व्यपोहति न संशयः। श्रीराम राम राम तिथिर्विष्णुः तथा वारः नक्षत्रं विष्णुरेव च योगश्च करणञ्चैव सर्वं विष्णुमयं जगत्। श्रीगोविन्द गोविन्द गोविन्द। अद्य श्री भगवतः आदिविष्णोः आदिनारायणस्य अचिन्त्यया अपरिमितया शक्त्या भ्रियमाणस्य महाजलौघस्य मध्ये परिभ्रमताम् अनेककोटि ब्रह्माण्डानाम् एकतमे पृथिवी अप्तेजः वायुवाकाश अहंकार महत् अव्यक्त आत्मकैः आवृणैः आवृते अस्मिन् महति ब्रह्माण्ड करण्ड मण्डले आधारशक्ति आदिकूर्मादि अनन्तोपरि प्रतिष्ठितानाम् अतलवितल सुतल तलातल रसातल महातल पादाल आख्यानां सप्तलोकानां ऊर्ध्वभागे भुवर्लोक सुवर्लोक महोलोक जनोलोक तपोलोक सत्यलोक आख्य। लोकषट्कस्य अधोभागे महा नालायमान फणिराज शेषस्य सहस्र फणामणि मण्डल मण्डिते दिग्दन्दी शुण्डादण्ड उत्तम्भिते लोक लोकाचलेन वलयिते लवणेक्षु सुरासर्पि दधिक्षीर शुद्धोदक अर्णवैः परिव्रते जम्बूप्लक्ष कुशक्रौञ्च शाकशाल्मली पुष्कराख्य सप्तद्वीपानां मध्ये जम्बूद्वीपे भारतवर्षे भारत किंपुरुष हरीलावृत भद्राश्व केतुमाल हिरण्यक रमणक कुरुवर्षाख्य नववर्षाणां मध्ये भारतवर्षे इन्द्रकशेरु ताम्रकभस्ति पुन्नाग गन्धर्व सौम्य वरुण भरतखण्डानां मध्ये भारत भरतखण्डे 50 कोटियोजन विस्तीर्ण भूमण्डले कर्मभूमौ दण्डकारण्ये समभूमि रेखायाः दक्षिणदिग्भागे श्रीशैलस्य आग्नेयदिग्भागे रामसेतोः उत्तरदिग्भागे गंगा यमुना सरस्वती भीमरथी गौतमी नर्मदा गंडकी कृष्णवेणी तुंगभद्रा चंद्रभागा मलापः कावेरी कपिला ताम्रपर्णी वेगवती पिनाकिनी क्षीरनद्यादि अनेक महानदी विराजिते वाराणसी चिदंबर श्रीशैल अहोबिल वेंकटाचल रामसेतु जम्बुकेश्वर कुंभघोन हालास्य गोकर्ण अनंतशयन गया प्रयागादि अनेक पुण्यक्षेत्र परिव्रते गोदावरी नद्याः तीरे सकल जगत् स्रष्टुः परार्धद्वय जीविनः ब्रह्मणः प्रथमे परार्धे 50 अब्दात्मके अतीते द्वितीये परार्धे 50 अब्दातौ प्रथमे वर्षे। प्रथमे मासे प्रथमे पक्षे प्रथमे दिवसे अह्नि द्वितीये यामे तृतीये मुहूर्ते पार्थिव कूर्म प्रलयानंद श्वेतवराह ब्राह्म सावित्राख्य सप्तकल्पानां मध्ये श्वेतवराह कल्पे स्वायंभुव स्वारोचिष उत्तमतामस रैवत चाक्षुषाख्येषु षट्सु मनुषु अतीतेषु सप्तमे वैवस्वत मन्वन्तरे अष्टाविंशति तमे कलियुगे प्रथमे पादे जम्बूद्वीपे युधिष्ठिर विक्रम शालिवाहन विजयाभिनंदन नागार्जुन कलिभूप आख्य शकपुरुष मध्य परिगणित शालिवाहनशके बौद्धावतारे ब्राह्म दैव पित्रिय प्राजापत्य बार्हस्पत्य सौरचान्द्र सावन नक्षत्राख्य नवमान मध्य परिगणितेन सौरचान्द्र मानद्वयेन प्रवर्तमाने प्रभवादीनां षष्ठ्याः संवत्सराणां मध्ये विश्वावसु नाम संवत्सरे दक्षिणायने ग्रीष्म ऋतौ कडकमासे शुक्लपक्षे पौर्णमास्यां शुभतिथौ वासरः स्थिरवासर युक्तायां श्रवणनक्षत्र युक्तायां सौभाग्ययोग भवकरण युक्तायां एवं गुणविशेषण विशिष्टायां पौर्णमास्यां शुभतिथौ। अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु योनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषेण इदानीन्तन मानुष्ये द्विजजन्म विशेषं प्राप्तवतः मम जन्माभ्यासात् जन्म प्रभृति एतत् क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धके च जाग्रत् स्वप्न सुषुप्ति अवस्थासु मनोवाक्काय கர்மேந்திரிய ஞானேந்திரிய வியாபாரைश्च சம்பாவிதானாம் ரகஸ்யகிருதானாம் பிரகாசகிருதானாம் பிரம்மஹனன சுராபான ஸ்வர்ணஸ்தேய குருதல்பகமன தத் சம்சர்க ஆக்யானாம் மகாபாதகானாம் மகாபாதக அனுமந்திருத்வாதீனாம் அதிபாதகானாம் சோமயாகஸ்த க்ஷத்ரிய வைஷ்ய வதாதீனாம் சமபாதகானாம் கோவதாதீனாம் உபபாதகானாம் மார்ஜார வதாதீனாம் சங்கலீகரணானாம் கிருமிகீட வதாதீனாம் மலினீகரணானாம் நிந்திததன ஆதான உபஜீவன ஆதீனாம் அபாத்ரீகரணானாம் மத்யாக்ரான ஆதீனாம் ஜாதிப்ரம்சகராணாம் விஹிதகர்ம தியாகாதீனாம் பிரகீர்ணகானாம் ஞானதः சகிருத் கிருதானாம் அஜ்ஞானதः அசகிருத் கிருதானாம் அத்யந்த அப்யஸ்தானாம் நிரந்தர அப்யஸ்தானாம் சிரகால அப்யஸ்தானாம் ஏவம் நவானாம் நவவிதானாம் பகூனாம் பகுவிதானாம் சர்வேஷாம் பாபானாம் சத்யः अपनोदनार्थं भास्करक्षेत्रे विनायकादि समस्तहरिहर देवतासन्निधौ अश्वत्थनारायण स्वामिसन्निधौ सुगन्धि कुन्दलाम्बा समेत कल्याण मातुर्भूतेश्वर स्वामिसन्निधौ रंगनायकी समेत रंगनाथ स्वामिसन्निधौ अखिलांडेश्वरी अम्बा समेत जम्बुकेश्वर स्वामिसन्निधौ पर्वतवर्धनी अम्बा समेत रामनाथ स्वामिसन्निधौ विशालाक्षी अम्बा समेत विश्वेश्वर स्वामिसन्निधौ समस्त देवतासन्निधौ पूर्णा पुष्कलाम्बा समेत हरिहरपुत्र स्वामिसन्निधौ गोमती अम्बा समेत शंकरनारायण स्वामिसन्निधौ छाया सुवर्चला अम्बा समेत सूर्यनारायण स्वामिसन्निधौ अष्टविनायक स्वामिसन्निधौ मुम्बादेवी सन्निधौ दुर्गालक्ष्मी सरस्वती सन्निधौ दैवब्राह्मण சந்நிதௌ ஸ்ராவண்யாம் பௌர்ணமாஸ்யாம் அத்யாய உபாகர்ம கரிஷ்யே. எல்லாரும் கையில் இருக்கிற பில்லை கீழே போட்டுட்டு ஜலத்தை தொட்டு கையை அலம்பிக்கணும். எல்லாரும் சொல்லணும். அதிக்ரூர மகாகாயா கல்பாந்த தகனோபமா பைரவாய நமஸ்துப்யம் அனுஜ்ஞாம் தாதுமர்ஹசி துர்போஜன துராலாப துஷ்பிரதிகிரஹ சம்பவம் பாபம் ஹர மம க்ஷிப்ரம் சஹ்யகன்யே நமோஸ்துதே. த்ரிராத்ரம் ஜாஹ்னவீதோயம் பஞ்சராத்ரந்து யாமுனே சத்யः புனாது காவேரி பாபம் ஆமரணாந்திகம் கங்கா கங்கேதி யோ ப்ரூயாத் யோஜனானாம் சதைரபி முச்யதே சர்வ பாபேப்யः விஷ்ணுலோகம் சகச்சதி. மாத்யான்னிக ஸ்நானார்த்தம் ஆவோஹிஷ்டேதி மந்த்ரைஹ புரோக்ஷணஞ்ச கரிஷ்யே. பவித்திரத்தை காதில் வச்சுக்கணும். பஞ்சபாத்திரத்தை ஜலத்தை 9 தடவை மேலே புரோக்ஷணம் பண்ணிக்கணும். ஓம் ஆபோஹிஷ்டா மயோ புவஹ ஸ்தான ஊர்ஜே ததாதனா மகேரணாய சக்ஷசே யோவசிவத மோரசஹ தஸ்ய பாஜயத இஹனஹ உஷதீரிவ மாதரஹ தஸ்மை அரங்கமாமவஹ யஸ்ஸக்ஷயாய ஜன்வதா ஆபோ ஜனயதாச்சனஹ. ஒரு ஆச்சமணியம் பண்ணணும். எல்லாரும் பவித்திரம் கையில் போட்டுக்கணும். வாத்தியார் கொடுத்த பூணில் எல்லாம் ஒன்று ஒன்றாவே கொடுக்க சொல்லியிருக்கேன். அதை செடுக்காக்காதிக்கு மொல்லமாக எடுத்துட்டு ஒரு ஒன்றா அவசரம் இல்லாமல் எடுத்து காலில் தனித்தனியாக செப்பரேட்டாக மாட்டின்னு வச்சுக்கணும். இப்போது எல்லோரும் சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வவிக்ன உபசாந்தயே. ஓம் பூஹ ஓம் புவஹ ஓகும் சுவஹ ஓம் மஹஹ ஓம் ஜனஹ ஓம் தபஹ ஓகும் சத்யம் ஓம் தத்சவிதுர்வரேண்யம் भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्सुवरो ममोपात्त समस्त दुरित क्षयद्वारा श्री परमेश्वर प्रीत्यर्थं श्रौतस्मार्त विहित नित्यकर्म अनुष्ठान सदाचार योग्यता सिद्ध्यर्थं ब्रह्मतेजः अभिवृद्ध्यर्थं यज्ञोपवीत தாரணம் கரிஷ்யே. எல்லாரும் ஜலத்தொட்டு கையை அலம்பிக்கணும், தலையில் கையை வச்சுக்கணும். யஜ்ஞோபவீத தாரண மகாமந்திரஸ்ய மூக்கத்தொடணும். பரபிரம்ம ரிஷி திருஷ்டுப் சந்தஹ செஸ்ட தொட்டுக்கணும். பரமாத்மா தேவதா யஜ்ஞோபவீத தாரணே விநியோகா. இப்போ ஒரு பூணெல்லாம் எடுத்துக்கணும். ரைட் ஹேண்ட் அப்பில் இருக்கணும், லெஃப்ட் ஹேண்ட் கீழே பஞ்சபாத்திரத்தை டச் பண்ணிட்டு இருக்கணும். மந்திரம் சொல்லணும். யஜ்ஞோபவீதம் பரமம் பவித்ரம் பிரஜாபதேஹ யத்சஹஜம் புரஸ்தாத் ஆயுஷ்யம் அக்ரியம் பிரதிமுஞ்ச சுப்ரம் யஜ்ஞோபவீதம் பலமஸ்து தேஜஹ ஓம் பூர்புவஸ்ஸுவஹ. ரெண்டாவது பொருள் எடுத்துக்கணும். யஜ்ஞோபவீதம் பரமம் பவித்ரம் பிரஜாபதேஹ யத்சஹஜம் புரஸ்தாத் ஆயுஷ்யம் அக்ரியம் பிரதிமுஞ்ச சுப்ரம் யஜ்ஞோபவீதம் பலமஸ்து தேஜஹ ஓம் பூர்புவஸ்ஸுவஹ. மூணாவது போனல் எடுத்துக்கலாம். யஜ்ஞோபவீதம் பரமம் பவித்ரம் பிரஜாபதேஹ யத்சஹஜம் புரஸ்தாத் ஆயுஷ்யம் அக்ரியம் பிரதிமுஞ்ச சுப்ரம் யஜ்ஞோபவீதம் பலமஸ்து தேஜஹ ஓம். எல்லாரும் பவித்ரம் காதில் வச்சுக்கலாம். ஒரு ஆஜமனிய மன்னம். அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவ நாராயண சொல்லணும். இப்போது பழைய புனலை பார்த்து அவுத்து எடுத்து களைஞ்சோடணும். பழைய புனல் எடுக்கணும். உபவீதம் பின்னதந்தும் ஜீர்ணம் கஷ்மலதூஷிதம் விசிருஜாமி ஜலே பிரம்மவர்ச்சஹ தீர்காயுஹு அஸ்து மே. இன்னொரு ஆஜமனியம் பண்ணணும். பவித்திரம் கையில் போட்டுக்கணும். இதுக்கப்புறம் உள்ளது அடுத்த பார்ட்டில் வரும். நமஸ்காரம். இப்போது மகாசங்கல்பமாயிருக்கு, யஜ்ஞோபவீத தாரணமாயிருக்கு. அடுத்தது காண்ட ரிஷி தர்ப்பணம். காண்ட ரிஷி தர்ப்பணத்துக்கு பஞ்சபாத்திரம், ஜலம், எள்ளு, அக்ஷதை, தாம்பாலம் எல்லாம் எல்லாம் பக்கத்தில் வச்சுக்கணும். கையில் பவித்திரம் இருந்ததுன்னா அப்படியே சொல்லணும். சுக்லாம்பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் ध्यायेत् சர்வவிக்ன உபசாந்தயே. ஓம் பூஹ ஓம் புவஹ ஓம் சுவஹ ஓம் மஹஹ ஓம் ஜனஹ ஓம் தபஹ ஓகும் சத்யம் ஓம் தத்சவிதுர்வரேண்யம் भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्सुवरो ममोपात्त समस्त दुरित क्षयद्वारा श्री परमेश्वर प्रीत्यर्थं श्रावण्यां पौर्णमास्याम् अध्याय उपाकर्माङ्गं प्राजापत्यादि काण्डर्षितर्पणं கரிஷ்யே. கையில் ஒரு உத்தனி ஜலம் விட்டு அலம்பிக்கணும். இப்போது அந்த எள்ளு அக்ஷதையெல்லாம் சேர்த்து அந்த பஞ்சபாத்திரத்தில் போட்டுக்கணும். பூனலை மாலையாக போட்டுக்கணும். தம்மை மேலே வச்சுக்கணும். ஒவ்வொரு உத்தனியாக கையில் ஜலம் விடணும். பிரஜாபதிம் काण्डऋषिं तर्पयामि। प्रजापतिं काण्डऋषिं तर्पयामि। प्रजापतिं काण्डऋषिं तर्पयामि। सोमं काण्डऋषिं तर्पयामि। सोमं काण्डऋषिं तर्पयामि। सोमं काण्डऋषिं तर्पयामि। अग्निं काण्डऋषिं तर्पयामि। अग्निं काण्डऋषिं तर्पयामि। अग्निं काण्डऋषिं तर्पयामि। विश्वान् देवान् काण्डऋषीन् तर्पयामि। विश्वान् देवान् काण्डऋषीन् तर्पयामि। विश्वान् देवान् काण्डऋषीन् तर्पयामि। सागुमितीः देवताः उपनिषदः तर्पयामि। सागुमितीः देवताः उपनिषदः तर्पयामि। सागुमितीः देवताः उपनिषदः तर्पयामि। याज्ञकीः देवताः उपनिषदः तर्पयामि। याज्ञकीः देवताः उपनिषदः तर्पयामि। याज्ञकीः देवताः उपनिषदः तर्पयामि। वारुणीः देवताः उपनिषदः तर्पयामि। वारुणीः देवताः उपनिषदः तर्पयामि। वारुणीः देवताः உபனிஷதः தர்ப்பயாமி. கையில் ஜலம் விட்டுண்டு கையை நன்னா தூக்கி விடணும். பிரம்மாணம் ஸ்வயம்புவம் தர்ப்பயாமி. பிரம்மாணம் ஸ்வயம்புவம் தர்ப்பயாமி. பிரம்மாணம் ஸ்வயம்புவம் தர்ப்பயாமி. இப்போது கையை நார்மலாக வச்சு விடணும். சதசஸ்பதிம் தர்ப்பயாமி. சதசஸ்பதிம் தர்ப்பயாமி. சதசஸ்பதிம் தர்ப்பயாமி. எல்லா ஜலத்தையும் கையில் விட்டு எல்லாத்தையும் விட்டுடலாம். பூனலை சரியாக போட்டுக்கணும். கையில் இருக்கிற பவித்திரத்தை காதில் வச்சுண்டு ஒரு ஆச்சமனம் பண்ணணும். அச்சுதாய நமஹ, அனந்தாய நமஹ, கோவிந்தாய நமஹ, கேசவா நாராயணா மாதவா கோவிந்தா விஷ்ணு மதுசூதனா திரிவிக்ரமா வாமனா ஸ்ரீதரா ரிஷிகேஷா பத்மநாபா தாமோதரா. ஓகே, காண்ட ரிஷி தர்ப்பணம் ஆயிடுத்து. அடுத்த பதிவில் பாக்கி உள்ள காண்ட ரிஷி ஹோமமும் வேதாரம்பமும் வரும். காண்ட ரிஷி ஹோமம் இப்போ மந்திரம் உண்டு. எல்லாரும் ஸ்வாஹாகாரம் சொல்லணும், அவ்வளோதான். பிரஜாபதயே காண்ட ரிஷயே ஸ்வாஹா. பிரஜாபதயே காண்ட ரிஷயே இதன்ன மம சோமாய காண்ட ரிஷயே ஸ்வாஹா. சோமாய காண்ட ரிஷயே இதன்ன மம அக்னயே காண்ட ரிஷயே ஸ்வாஹா. அக்னயே காண்ட ரிஷயே। இதன்ன மம சாகுமிதீபியः தேவதாபியः உபனிஷத்பியः ஸ்வாஹா. சாகுமிதீபியः தேவதாபியः உபனிஷத்பியः இதன்ன மம யாஜ்ஞகீபியः தேவதாபியः உபனிஷத்பியः ஸ்வாஹா. யாஜ்ஞகீபியः தேவதாபியः உபனிஷத்பியः இதன்ன மம வாருணேபியः தேவதாபியः உபனிஷத்பியः ஸ்வாஹா. வாருணேபியः தேவதாபியः உபனிஷத்பியः இதன்ன மம பிரம்மணே ஸ்வயம்புவே ஸ்வாஹா. பிரம்மணே ஸ்வயம்புவே இதன்ன மம சதசஸ்பதிம் அத்புதம் பிரியம் இந்திரஸ்ய காம்யம் சனிம்மேதா அயாசிஷம் ஸ்வாஹா. சதசஸ்பதயே இதன்ன மம. அடுத்தது வேதாரம்பம். அதுக்குள்ள வாத்தியார், நம்மளுக்கெல்லாம் வாத்தியாராக இருக்கிற குரு ஒரு வேதம் சொல்லிக் கொடுப்பார். அந்த வேதத்தை கற்றுக்கணும். இதுக்கப்புறம் வேதாரம்பம். ஸ்ரீ குருப்யோ நமஹ. ஆவணியாவட்டம் வேதாரம்பம். எல்லாரும் சுக்லாம் பரதரம் விஷ்ணும் சசிவர்ணம் சதுர்புஜம் பிரசன்னவதனம் தியாயேத் சர்வவிக்ன உபசாந்தயே. ஓம் பூஹ் ஓம் புவஹ ஓம் சுவஹ ஓம் மஹஹ ஓம் ஜனஹ ஓம் தபஹ ஓம் சத்யம் ஓம் தத்சவிதுர்வரேண்யம் भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्सुवरो ममोपात्त समस्त दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थं श्रावण्यां पौर्णमास्यां अध्याय उपाकर्मणि வேதாரம்பம் கரிஷ்யே. எல்லாரும் ஸ்ரீ குருப்யோ நமஹ. ஹரிஹி ஓம். இஷேத்வா ஊர்ஜேத்வா வாயவஸ்தா உபாயவஸ்தா தேவோ வஹ சவிதா பிரார்ப்பயது ஸ்ரேஷ்டதமாய கர்மணே ஆப்யாயத்வம் அக்னியாஹ தேவபாகம் ஊர்ஜஸ்வதீஹ பயஸ்வதீஹ பிரஜாவதீஹ அனமீவாஹ அயக்ஷ்மாஹ மாவஹ ஸ்தேன ஈஷத மாघशगुं सह रुद्रस्य हेतिः परिवह वृणक्तु ध्रुवाः अस्मिन् गोपतौ स्याता बह्वीः यजमानस्य पशून् पाहि यज्ञस्य घोषदसि प्रत्युक्षितं। रक्षः प्रत्युष्टाः अरातयः प्रेयमगात् धिषणा बर्हिः अच्छा मनुना कृता स्वधया वितष्टा त आवहन्ति कवयः पुरस्तात् देवेभ्यः जुष्टम् इह बर्हिः आसदे देवानां परिषूतम् असि वर्षवृद्धम् असि देवबर्हिः मात्वा अन्वक् मातिर्यक् पर्वते राध्यासम् आच्छेत्ताते मारिषं देवबर्हिः सतवलुषं विरोह सहस्रवलुषाः विवयं रुहेम पृथिव्याः सम्पृचः पाहि सुसम्भृता त्वा सम्भरामि अदित्यै रास्नासि इन्द्राण्यै सन्नहनं पूषाते ग्रन्थिं ग्रत्स्नातु सते मास्थात् इन्द्रस्य त्वा बाहुभ्याम् उद्यच्छे बृहस्पतेः मूर्ध्ना हरामि उर्वन्तरिक्षम् अन्विः देवङ्गमम् असि शुन्धध्वं दैव्याय कर्मणे देवयज्ञायै मातरिश्वनः घर्मोऽसि द्यौरसि पृथिव्यसि विश्वधाया असि परमेण धाम्ना दृगुंहस्व माह्वाः वसूनां पवित्रमसि शतधारं वसूनां पवित्रमसि सहस्रधारं हुतस्तोकः हुतोद्रप्सः अग्नये बृहते नाकाय स्वाहा द्यावा पृथिवीभ्यां सा विश्वायुः सा विश्वव्यचाः सा विश्वकर्मा सम्पृच्छध्वं ऋतावरीः ऊर्मिणीः मधुमत्तमाः मन्त्राधनस्य सातये सोमेन त्वा आतनच्मि इन्द्राय दधि विष्णो हव्यं रक्षस्व कर्मणे वां देवेभ्यः शकेयं वेषायत्वा प्रत्युष्टं रक्षः। प्रत्युष्टाः अरातयः धूरसी धूर्व धूर्वन्तं धूर्वतं योऽस्मान् धूर्वति तन्धूर्व यं वयं धूर्वामः त्वं देवानाम् असि सस्नितमं पप्रितमं जुष्टतमं वह्नितमं देवहूतमम् अहृतमसि हविर्धानं दृगुंहस्व माह्वाः मित्रस्य त्वा चक्षुषा प्रेक्षे माभेः मा संविक्थाः मा त्वा हिगुंसिषम् उर्वाताय देवस्य त्वा सवितुः प्रसवे अश्विनोः बाहुभ्यां पूष्णः हस्ताभ्याम् अग्नये जुष्टं निर्वपामि अग्निशोमाभ्याम् इदं देवानाम् इदमुनः सह स्फात्यैत्वा नारात्यै सुवरभि विखेशं वैश्वानरं ज्योतिः दृगुंहन्तां दुर्याः द्यावापृथिव्योः उर्वन्तरिक्षम् अन्विः अदित्यास्त्वा उपस्थे साधयामि अग्ने हव्यं रक्षस्व। हरिः ओं। ब्रह्मसन्धत्तं तन्मे जिन्वतं क्षत्रगुं सन्धत्तं तन्मे जिन्वतं इषगुं सन्धत्तं तां मे जिन्वतम् ऊर्जगुं सन्धत्तं तां मे जिन्वतं रयिगुं सन्धत्तं तां मे जिन्वतं पुष्टिगुं सन्धत्तं तां मे जिन्वतं प्रजागुं सन्धत्तं तां मे जिन्वतं पशून् सन्धत्तं तान् मे जिन्वतम्। हरिः ओं। हरिः ओं। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येम अक्षभिः यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसः तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रः वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः तार्क्ष्यः अरिष्टनेमिः स्वस्ति नः बृहस्पतिः दधातु। हरिः ओं। हरिः ओं। संज्ञानं विज्ञानं प्रज्ञानं जानते। அபிஜானத் சங்கல்பமானம் பிரகல்பமானம் உபகல்பமானம் உபக்ளுப்தம் क्लुप्तं श्रेयः वसीयः आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मान् तेजस्वान् आतपन् तपन् अभितपन् रोचनः रोचमानः शोभनः शोभमानः कल्याणः दर्शा दृष्टा दर्शता विश्वरूपा सुदर्शना आप्यायमाना प्यायमाना आप्याया सोनृतेरा आपूर्यमाना पूर्यमाना पूरयन्ती पूर्णा पौर्णमासी। हरिः ओम्। हरिः ओम्। प्रसुग्मन्ता धियसानस्य सक्षणी वरेभिः वरान् अभि सुप्रसीदत अस्माकम् इन्द्रः उभयं जुजोषति यत् सौम्यस्य अन्धसः बुबोधति अनृक्षराः ऋजवः सन्तु पन्थाः येभिः सखायः यन्तिनः वरेयं समर्यमा संभगो नः निनीयात् संजास्पत्यं सुयममस्तु देवाः। हरिः ओम्। अथातः दर्शपूर्णमासौ व्याख्यास्यामः। प्रातः अग्निहोत्रं हुत्वा अन्यमाहवनीयं प्रणीय अग्निनन्वदधाति नगदश्रियः अन्यमग्निं प्रणयति। हरिः ओम्। हरिः ओम्। अथ कर्माणि आचारात् यानि गृह्यन्ते। हरिः ओम्। हरिः ओम्। अथातः सामयाचारिकान् धर्मान् व्याख्यास्यामः। हरिः ओम्। हरिः ओम्। अथ शिक्षां प्रवक्ष्यामि। पाणिनीयं मदं यथा। हरिः ओम्। हरिः ओम्। पञ्चसंवत्सरमयं युगाध्यक्षं प्रजापतिं। हरिः ओम्। हरिः ओम्। मयरसत जभन लघुसंमितं भ्रमति वाङ्मयं जगति यस्य। हरिः ओम्। हरिः ओम्। गौः गुमा जुमा क्षमा क्षा क्षमा क्षोणी क्षितिः अवनिः। हरिः ओम् हरिः ओम्। अ ऋलुक् ए ओङ् ऐ औच् हयवरट् लन् ञमङननम् झभङ् घढधस् जपकडदस् ख फ छ ठ थ चडतव कपयि शशसर् हल् इति माहेश्वराणि सूत्राणि वृद्धिरादैच अदेङ्गुणः। हरिः ओम् हरिः ओम्। अधश्छन्दसां विवृत्तिं व्याख्यास्यामः। हरिः ओम् हरिः ओम्। गीर्णश्रेयः। हरिः ओम्। धेनवश्रीः रुद्रस्तु नम्यः भगो हि याज्यः धन्येयं नारी धनवान् पुत्रः। हरिः ओम् हरिः ओम्। अथ वर्णसमाम्नायः। हरिः ओम् हरिः ओम्। अथातः धर्मजिज्ञासा। हरिः ओम् हरिः ओम्। अथातः ब्रह्मजिज्ञासा। हरिः ओम् हरिः ओम्। अग्निमीले पुरोहितं यज्ञस्य देवं ऋत्विजं होतारं रत्नधातमं। हरिः ओम् हरिः ओम्। शन्नो देवीः अभीष्टये आपो भवन्तु पीतये संयोः अभिस्रवन्तु नः। हरिः ओम्। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ तत्सद्। ஸ்வீகிருதா வை வேதாக. எல்லாரும் பவித்திரத்தை அவுத்து போட்டுட்டு ஆற்று சுவாமிக்கு ஒரு தீபாராதனை காட்டி ஒத்தின்னு சுவாமி நமஸ்காரம் பண்ணி பெரியவாள் எல்லாரையும் நமஸ்காரம் பண்ணி அக்ஷதையை போட்டுண்டு ஹாரத்தி எடுத்து வாசலில் கொட்டிட்டு அதுக்கப்புறம் எல்லோரும் போஜனம் பண்ணணும். எல்லாம் தெய்வங்களோட அனுகிரகம், மகா பெரியவா குருவோடைய அனுகிரகம், அம்பாளுடைய அனுகிரகம், பரமேஸ்வரனுடைய அனுகிரகம், குலதெய்வத்தினுடைய அனுகிரகம், எந்த விதமான குறவும் இல்லாமல் எல்லோரும் மேலே மேலே சௌக்கியமாக இருக்கணும். இதே மாதிரி வேதங்கள்லாம் அத்தியனம் பண்ணி நல்லா ஆரோக்கியமாக இருந்துட்டு எல்லோரும் உத்தியோகத்தில் படிப்பில் எல்லாம் பெருசாக வந்து நல்லா மேலே மேலே ஐஸ்வர்யத்தோட குழந்தை குட்டிகளோட நன்னா இருக்கணும்னு சொல்லி பகவானை பிரார்த்தனை பண்ணிக்கிறேன். நமஸ்காரம். ரொம்ப ஆவணியாகட்டும் இல்லை நல்லபடியாக பூனெல்லாம் போட்டதுக்கப்புறம் ஆசீர்வாத மந்திரம். ஓம். सर्वस्याप्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति। वृद्ध्या स्म हव्यैर्नमसोपसद्य मित्रं देवं मित्रधेयन्नोऽस्तु। अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः सवीराः। नवो नवो भवति जायमानोऽह्नाङ्केतुरुषसा मेत्यग्रे। भागं देवेभ्यो विदधात्यायन्प चन्द्रमास्तिरति दीर्घमायुः। सुमङ्गलीरियं वधूरिमागुं समेत पश्यता। सौभाग्यमस्यै दत्त्वा याथास्तं विपरेतन। इमां त्वमिन्द्रमीढ्वः सुपुत्रागुं सुभगां कुरु। दशास्यां पुत्रानाधेहि पदिमेकादशं कृधि। शतमानं भवति शतायुः पुरुषः शतेन्द्रियः। आयुष्येवेन्द्रिये प्रतितिष्ठति। श्रीवर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते। धान्यं धनं पशुं बहुपुत्रलाभं सदसंवत्सरं दीर्घमायुः। सविता पश्चादात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात्। सविता नः सुवतु सर्वतातिं सविता नो रासतां दीर्घमायुः। आयुर्विश्वायुर्विश्वं विश्वमायुरसीमहि। प्राजां त्वष्टारा धीनिधे ह्यस्मे शातञ्जी वेम शारदो वायन्ते। तद्दीर्घमित्याहुरायुर्वै दीर्घमायुषोऽवरुध्ये। श्रावणमुहूर्तः सुमुहूर्तोऽस्तीति भवन्तो महान्तः सम्यक् अनुगृह्णन्तु। सुमुहूर्तोऽस्तु। मङ्गलानि भवन्तु।